शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। दृश्यपदार्थः इदानीं सिद्धान्तबिन्दौ अष्टमस्य श्लोकस्य व्याख्यानं विचार्यते। तत्र दृक् दृश्यम् इति पदार्थो द्विविधः। तत्र दृक्पदार्थः अस्माभिर्विचारितः। इदानीं दृश्यपदार्थो विचार्यते। सः दृश्यपदार्थोऽपि त्रिविधः। सोऽपि त्रिविधः अव्याकृतमूर्तामूर्तभेदात्। दृश्यपदार्थः त्रिविधो भवति। अव्याकृतं मूर्तम् अमूर्तम् इति। आदौ अव्याकृतः पदार्थः, द्वितीयः मूर्तः पदार्थः, न द्वितीयः अमूर्तः स्वीकरणीयः। अत्र क्रमः अन्यः वर्तते, किन्तु व्याख्याने अन्यः क्रमः दृश्येत। अव्याकृतम् अमूर्तं मूर्तम् इति त्रिविधः दृश्यपदार्थः। तत्र अव्याकृतं नाम किम् इत्येतदिदानीमुच्यते। तत्र सा भासा अविद्या मूर्तामूर्तप्रपञ्चबीजशक्तिरूपा तदजन्यत्वे अपि तन्निवृत्तौ निवर्तमानत्वेन तद्व्याप्यैः चैतन्यतत्सम्बन्धजीवेश्वरविभागचिदाभासैः सह अनादित्वात् अव्याकृतम् इत्युच्यते। अव्याकृतं नाम सा भासा अविद्या। सा भासा इत्युक्ते आभासेन सह वर्तते इति सा भासा। सह बहुव्रीहिः। चिदाभासेन सह विद्यमाना अविद्या, चिदाभाससहिता अविद्या। प्रायः इयमेव सर्वत्र अव्याकृतशब्देनाभिधीयते, किन्तु केवला अविद्या एव अत्र अव्याकृतशब्देन नोच्यते। अविद्यया सह अविद्याव्याप्यं सर्वमपि अव्याकृतम् इत्येवोच्यते।
तदजन्यत्वे अपि तन्निवृत्तौ निवर्तमानत्वेन तद्व्याप्यैः चैतन्य तत्संबंध जीवेश्वर विभाग चिदाभासैः सह इत्यस्ति। एतैः सह अविद्या अव्याकृताख्या भवति। एतैः सह नाम अविद्याव्याप्यैः सह, तद्व्याप्यैः नाम अविद्याव्याप्यैः इत्यर्थः। तत्र पूर्वम् अस्माभिर्दृष्टं दृश्यप्रपञ्चो नाम पूर्वमेव त्रिविधत्वेन दृश्यप्रपञ्चः अभिहितः। अविद्या तद्व्याप्य तत्कार्यात्मकः इति पूर्वमस्माभिर्दृष्टम्। दृश्यपदार्थः नाम अविद्या, अविद्याव्याप्य अविद्याकार्यात्मकः इति। तत्र प्रायः वेदान्ते अविद्या अविद्याकार्याणि च उच्यन्ते, किन्तु अत्र आचार्यैः अविद्याव्याप्यम् इत्यन्यदपि किञ्चिदुक्तं वर्तते। अविद्या अस्ति, अविद्यायाः कार्याणि सर्वाणि नामरूपादीनि, नामरूपकर्माणि अविद्याकार्याणि भवन्ति, किन्तु अविद्याव्याप्यम् इत्यन्यः कश्चन पदार्थो वर्तते। अविद्याव्याप्यम् इत्युक्ते किम् इत्येतदिदानीम् उच्यते। तदजन्यत्वे अपि, अविद्या अजन्यत्वे अपि नाम अविद्या अकार्यत्वे अपि तन्निवृत्तौ निवर्तमानत्वेन, अत्र अनादित्वात् इत्यपि सम्बध्यते। अनादित्वात् तन्निवृत्तौ निवर्तमानत्वेन तद्व्याप्यैः इत्यन्वयः। अविद्याव्याप्यः अनादिर्भवति। के अनादयः इत्युक्ते अविद्याचैतन्य संबंधः इत्येकः अनादिः। अविद्याचैतन्य संबंधः अपि अनादिर्भवति। यथा अविद्या अनादिः तथैव अविद्याचैतन्य संबंधोऽपि अनादिरेव भवति। जीवेश्वर विभागः, जीवेश्वर भेदः अपि अनादिरेव भवति। चिदाभासः अपि अनादिरेव, नाम अविद्यायां यः चिदाभासो वर्तते सः चिदाभासोऽपि अनादिः। अपि च अविद्यायाः निवृत्तौ एव एतेषामपि निवृत्तिर्भवति। एतेषाम् अनादित्वात् एतेषाम् अविद्याजन्यत्वं नास्ति। तस्मात् अनादित्वात् तदजन्यत्वे अपि इत्यन्वयः क्रियते। अनादित्वात् तदजन्यत्वे अपि नाम अविद्या अजन्यत्वे अपि तन्निवृत्तौ निवर्तमानत्वेन नाम अविद्यानिवृत्तौ एतेषामपि निवृत्तिर्भवति इत्यतः एते पदार्थाः तद्व्याप्याः इत्युच्यन्ते, नाम अविद्याव्याप्याः इति। यदा यदा अविद्या अस्ति तदा तदा एतेपि सन्ति, यदा अविद्या नास्ति तदा एतेपि न सन्ति इति अविद्याव्याप्याः इत्युच्यन्ते एते पदार्थाः।
अनादित्वात् एतेषाम् अविद्या कार्यत्वं वक्तुं न शक्यते किन्तु अविद्या समनीयताः अविद्या व्याप्याः इत्येते पदार्थाः कथ्यन्ते। एते के इति इदानीमेव उक्तं। चैतन्य तत्सम्बन्धः नाम चैतन्य अविद्या एतयोः मध्ये यः सम्बन्धो वर्तते सः सम्बन्धः चैतन्य अविद्या सम्बन्धः इत्येकः अविद्याव्याप्यः, अपरः जीवेश्वर विभागः, तृतीयः चिदाभासः। एते त्रयोपदार्थाः अविद्या समनीयताः वर्तन्ते। एतैः सह अविद्या तस्याः अविद्यायाः विशेषणं किञ्चित् वर्तते। मूर्तामूर्तप्रपञ्चबीजशक्तिरूपा इयम् अविद्या मूर्तामूर्तात्मकस्य प्रपञ्चस्य बीजशक्तिरूपा भवति, बीजरूपा भवति, कारणरूपा भवति। एतस्याः अविद्यायाः एव मूर्तामूर्तात्मकः सर्वोऽपि प्रपञ्चः सृज्यते। इति मूर्तामूर्तप्रपञ्चबीजशक्तिरूपा अविद्या एतैः अविद्याव्याप्यैः सह अव्याकृतम् इत्युच्यते। एतत् सर्वं मिलित्वा अव्याकृतशब्दवाच्यं भवति। किम्? अविद्या अविद्याव्याप्याः पदार्थाः च सर्वे मिलित्वा अव्याकृतम् इत्युच्यते। इति एकः दृश्यपदार्थः। द्वितीयः दृश्यपदार्थः तस्मात् पूर्वमेव अयञ्च अव्याकृतपदार्थः ईश्वरोपाधिः। अयम् अव्याकृतपदार्थः ईश्वरस्य उपाधिर्भवति। सा च स्वयं जडा अपि अजडेन चिदाभासेन उज्ज्वलिता पूर्वपूर्वसंस्कार जीवकर्म प्रयुक्ता सती शब्दस्पर्शरूपरसगन्धात्मकानि आकाशवायुतेजो जलपृथिव्याख्यानि पंचमहाभूतानि जनयति। सा च सा नाम अविद्या एतैः अविद्याव्याप्यैः सह वर्तमाना अविद्या स्वयं जडा अपि अविद्या स्वरूपेण जडा भवति, अचेतना भवति। तथापि अजडेन चिदाभासेन उज्ज्वलिता सती। इयमेव अविद्या अजडेन नाम चेतनरूपेण चिदाभासेन उज्ज्वलिता भवति, प्रकाशिता भवति, व्याप्ता भवति, प्रकाशेन व्याप्ता भवति। तथा सति अपि च पूर्वपूर्वसंस्कार जीवकर्म प्रयुक्ता सती। अत्र सृष्टेः उपादानं तु अविद्या, किन्तु तत्र निमित्तकारणं किञ्चित् भवति। तत् किम् इत्येतदुच्यते।
पूर्वपूर्व संस्कार जीवकर्म प्रयुक्ता सती। पूर्वपूर्व संस्कारः नाम पूर्वस्यां सृष्टौ यद्यदासीत् तस्य संस्कारः प्रलयसमये अपि तिष्ठति अविद्याया। सः संस्कारः अस्याः सृष्टेः कारणं भवति। नाम पूर्वसृष्टौ ये पदार्थाः आसन् तत्संस्कारवशात् तत्सजातीयाः एव पदार्थाः अस्यामपि सृष्टौ सृज्यन्ते। तस्मात् पूर्वसृष्टौ पूर्वसृष्टेः संस्कारः अस्याः सृष्टेः सहकारी साधनं भवति इत्येकः अंशः। अपि च तत्र अपरम् अपि सहकारी कारणं वर्तते जीवकर्म प्रयुक्ता इति। जीवकर्म पूर्वसृष्टौ जीवानां यानि कर्माणि आसन् तानि कर्माणि एव अस्याः सृष्टेः प्रयोजकानि भवन्ति। अस्यां सृष्टौ यद्यत् सृष्टव्यं किं किं सृष्टव्यम् इत्यत्र पूर्वस्यां सृष्टौ अस्माभिः जीवैः यानि कर्माणि कृतानि तानि प्रयोजकानि भवन्ति। अस्माकं पूर्वकर्मानुसारेण एव इयं सृष्टिरपि ईश्वरेण क्रियते। तस्मात् पूर्वपूर्वसंस्कारः जीवकर्माणि एतानि सृष्टेः सहकारिकारणानि भवन्ति। तेन प्रयुक्ता सती पूर्वपूर्वसंस्कार जीवकर्म प्रयुक्ता सती इयम् अविद्या। अत्र अविद्या इत्युक्ते माया एव। अव्याकृतशब्दवाच्या माया एव अत्र अविद्या इत्युक्ता वर्तते। ईश्वरोपाधिः तत्र अविद्यायाः मायायाश्च को भेदः इत्युक्ते तत्र पदार्थः भिन्नः नास्ति। अविद्या एव माया इत्युच्यते, किन्तु आवरणशक्तिप्राधान्येन सा अविद्या इत्युच्यते। विक्षेपशक्तिप्राधान्येन माया इत्युच्यते इति क्वचित् अनयोर्भेदः कृतो वर्तते। सा एव अविद्या आवरणशक्तिप्रधाना सती अविद्या इत्युच्यते। विक्षेपशक्तिप्रधाना सती माया इत्युच्यते इति मायाविद्ययोः ईषद्भेदः पूर्वाचार्यैः क्वचित् कृतो वर्तते। शब्दस्पर्शरूपरसगन्धात्मकानि आकाशवायुतेजो जलपृथिव्याख्यानि पञ्चमहाभूतानि जनयति। आदौ इयम् अविद्या पञ्चमहाभूतानि जनयति। क्वचित् अस्माभिर्दृश्यते आत्मन आकाशः सम्भूतः। एतत् सर्वम् आत्मनः उत्पद्यते इति अन्यत्र अस्माभिः पठितं वर्तते। क्वचिदन्यत्र श्रूयते ब्रह्मणः उत्पन्नमिदं सर्वमिति।
क्वचित् आत्मनः तस्माद्वा एतस्माद् आत्मन आकाशः सम्भूतः इति क्वचिदस्ति। अन्यत्र यतो वा इमानि भूतानि जायन्ते तत्र तु ब्रह्मणः उत्पन्नम् इत्युक्तम्। अनयोः समन्वयः कथं सिद्ध्यति इति चेत् आत्मा एव ब्रह्म इति सरलतया अनयोः विरोधः परिहर्तुं शक्यते। आत्मा एव ब्रह्म तस्मात् आत्मनः सम्भूतम् इत्युच्यते चेदपि ब्रह्मणः सम्भूतम् इत्येवार्थः इति तत्र परिहारः सुलभो वर्तते। किन्तु अत्र किमुच्यते अविद्यया इति, अविद्या जनयति इति। अत्रापि ईषद्विरोधः भाति। अन्यत्र आत्मा आत्मा एव जगत्कारणत्वेनाभिहितो वर्तते, अत्र अविद्या जगत्कारणत्वेनाभिहितो अभिहिता वर्तते इति ईषद्विरोधः प्रतिभाति। अस्य कः परिहारः इत्युक्ते यद्यपि अविद्या जनयति तथापि अविद्यायाः स्वतः सत्ताराहित्यात् आत्माश्रिता अविद्या एव एतानि भूतानि जनयति। आत्मनः आत्मानं विना इयम् अविद्या जनयितुं न शक्नोति। आत्माश्रिता सती आत्मनः उपाधिभूता सती इयम् अविद्या भूतानि जनयति इत्यतः वस्तुतः एतानि आत्मनः एव उत्पद्यन्ते। तस्मात् तत्र वस्तुतः विरोधो नास्ति। पंचभूतानि पंचमहाभूतानि जनयति। एतानि महाभूतानि सूक्ष्मभूतानि भवन्ति। पंचसूक्ष्मभूतानि जनयति। एतेषां पंचभूतानां गुणाः उक्ताः वर्तन्ते शब्दस्पर्शरूपरसगन्धात्मकानि इति। अत्र किञ्चित् अवधेयम्। नैयायिकानां मते गुणगुणिनोः भेदः उच्यते, किन्तु वेदान्तिनां मते गुणगुणिनोः भेदः नोच्यते, गुणगुणिनोः तादात्म्यमेव उच्यते। गुणः गुणिनः अभिन्नः एव भवति। गुणगुणिनोस्तादात्म्याङ्गीकारात् अत्र शब्दस्पर्शरूपरसगन्ध आत्मकानि इत्युक्तम्। आत्मकानि इत्युक्ते तत्स्वरूपाणि इत्यभिप्रायः। गुणगुणिनोः अभेदः अत्र विवक्षितो भवति। नैयायिकरीत्या तु शब्दस्पर्शरूपरसगन्ध गुणकानि इति वक्तव्यं भवति, किन्तु अत्र गुणकानि इति नोक्तम्, अत्र आत्मकानि इत्युक्तं वर्तते। तस्य अभिप्रायः अस्माकं मते गुणगुणिनोः भेदः नाङ्गीक्रियते इति। गुणगुणिनोः तादात्म्यम् एव अस्माभिर्वेदान्तिभिः स्वीक्रियते। तस्मात् आत्मकानि
इति प्रयोगः। तत्र इतः अमूर्तः दृश्यपदार्थः आरब्धो भवति। अव्याकृत आदौ अमूर्तपदार्थस्य सृष्टिर्भवति, अभिव्यक्तिर्भवति। अमूर्तपदार्थः इत्युक्ते सूक्ष्मपदार्थः इत्यभिप्रायः। सूक्ष्मभूतानि तस्य सूक्ष्मानि कार्याणि च अमूर्तपदार्थे अंतर्भवन्ति। पंचमहाभूतानि जनयति। तत्र पूर्वपूर्वभूतभावापन्नायाः अविद्यायाः उत्तरोत्तरं प्रतिकारणत्वात् पूर्वपूर्वभूतगुणानाम् उत्तरोत्तरभूतेषु अनुप्रवेशः। इदानीम् अत्र कस्यचित् चोद्यस्य अवसरो वर्तते। आकाशाद्वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी इत्यस्ति। नाम पूर्वस्मात् भूतात् उत्तरोत्तरं भूतमुत्पन्नम् इति श्रूयते। तथा सति सर्वाणि अपि अविद्याकार्याणि इति कथं वक्तुं शक्यते? पंचानि अपि भूतानि अविद्याकार्याणि इति कथं वक्तुं शक्यते? केवलस्य आकाशस्य अविद्याकार्यत्वं सम्यक्, किन्तु वायोः अविद्याकार्यत्वं कथं वक्तुं शक्यते? वायोः कारणं तु आकाशः। तस्य इदमुत्तरम्। पूर्वपूर्वभूतभावापन्नायाः अविद्यायाः, अविद्या एव आदौ आकाशस्य रूपं भजते। ततः आकाशः इत्युक्ते वस्तुतः अविद्या एव। आकाशरूपे वर्तमाना अविद्या, आकाशरूपेण वर्तमाना अविद्या इत्यपि वक्तुं शक्यते। यथा घटः एव मृद्रूपं भजते, मृदेव घटरूपं भजते इत्युक्ते घटरूपेण वर्तमाना मृत् इति वक्तुं शक्यते। तथैव आकाशरूपेण वर्तमाना अविद्या वायुं जनयति इति वक्तुं शक्यते। तथैव वायुरूपेण वर्तमाना अविद्या अग्निं जनयति, अग्निरूपेण वर्तमाना अविद्या जलं जनयति, जलरूपेण वर्तमाना अविद्या पृथिवीं जनयति। तस्मात् सर्वाणि अपि भूतानि अविद्याकार्याणि इत्येतदवगन्तुं शक्यते। तदेव इहाभिधीयते पूर्वपूर्वभूतभावापन्नायाः अविद्यायाः। पूर्वपूर्वभूतः भूतम् इत्युक्ते आकाशादिभूतम्। उत्तरभूतापेक्षया यद्यत् पूर्वं भवति तद्भावापन्नायाः अविद्यायाः उत्तरोत्तरं प्रति कारणत्वात् तादृशी अविद्या उत्तरोत्तरं भूतं प्रति कारणं भवति। इत्युक्ते सर्वस्यापि भूतस्य अविद्या एव कारणं भवति
इत्येतद् अवगन्तुं शक्यते। अपि च तस्मादेव पूर्वपूर्वभूतगुणानाम् उत्तरोत्तरभूतेषु अनुप्रवेशः। पूर्वेषु भूतेषु ये गुणाः सन्ति ते उत्तरोत्तरभूतेषु प्रविशन्ति। पञ्चदश्याः द्वितीये प्रकरणे एतत् सर्वं स्पष्टतरम् उक्तं वर्तते। पञ्चभूतविवेकप्रकरणे एतत् सर्वं स्पष्टतया अभिहितं वर्तते, व्याख्यातं वर्तते। पूर्वपूर्वभूतगुणानां नाम आकाशस्य गुणः शब्दः, यस्मात् वायुराकाशादुत्पन्नः तस्मात् वायौ आकाशस्य गुणस्य अनुप्रवेशो भवति। वायौ अपि शब्दः वर्तते, वायौ बीसीति शब्दनम्, स्मर्यते वा? जले बुलु बुलु ध्वनिः एतत् सर्वं द्वितीये प्रकरणे वर्तते। पञ्चदश्याः द्वितीये प्रकरणे पूर्वपूर्वभूतगुणानाम् उत्तरोत्तरभूतेषु अनुप्रवेशः। एवम् अविद्यातः एव अंधकारोऽपि भावरूपः एव आवरणात्मा चाक्षुषज्ञानविरोधी आलोकनाश्यश्च झटिति महाविद्युदादिवत् आविर्भवति तिरोभवति च इति सिद्धान्तः। इदानीम् अंधकार विषये उच्यते। अंधकारः नाम प्रकाशस्य अभावः इति नैयायिकैरङ्गीक्रियते। नैयायिकरीत्या अंधकारः नाम कश्चन भावपदार्थो नास्ति। अंधकारः भावपदार्थः न इति नैयायिकैरुच्यते। तेषां मते अंधकारः प्रकाशस्य अभावो भवति। किन्तु सिद्धान्तिनः नाम वयं वेदान्तिनः मीमांसकाश्च पूर्वमीमांसकाश्च अंधकारं भावपदार्थमेव वदामः। अंधकारः इत्युक्ते कश्चन भावपदार्थः, न तु अभावः, न तु प्रकाशस्य अभावः इत्यस्माकं मतम्। तदेव अत्राभिधीयते। एवं नाम यथा पंचभूतानि अविद्यातः उत्पन्नानि तथैव अविद्यातः एव अविद्यायाः एव अंधकारः अपि भावरूपः एव। अंधकारः भावरूपः इति सिद्धान्तः। अंधकारः प्रकाशस्य अभावः न भवति, सः भावरूपः आवरणात्मा। आवरणात्मा कश्चन भावरूपः पदार्थः। आवरणात्मा नाम आवारकः इत्यभिप्रायः। यथा कश्चन पटः अस्माकं दृष्टिम् आवृणोति, चक्षुषः दृष्टिम् आवृणोति, तथैव अंधकारः अपि अस्माकं दृष्टिम् आवृत्य तिष्ठति। तस्मात् अंधकारे वयं घटादिकं द्रष्टुं न शक्नुमः। इति सिद्धान्तिनः अभिप्रायः।
चाक्षुषज्ञानविरोधी अयम् आवरणात्मा पदार्थः चाक्षुषज्ञानविरोधी भवति। यथा चक्षुषः पुरतो विद्यमानः पटः चाक्षुषज्ञानविरोधी भवति, तथैव अंधकारोऽपि चक्षुषः दृष्टेः आवरणं कृत्वा चाक्षुषज्ञानविरोधी भवति। अपि च अयं पदार्थः आलोकनाश्यो भवति। यदा प्रकाशः आविर्भवति तदा अयम् अंधकारः झटित्येव नश्यति। झटिति महाविद्युदादिवत् आविर्भवति तिरोभवति च। अयम् अंधकारः यदि कश्चन भावपदार्थः तर्हि झटिति कथम् आगन्तुं शक्नोति? यथा कश्चन महान् भावपदार्थः तस्य आगमने समयः अपेक्षते, झटित्येव एकस्मिन्नेव क्षणे आगन्तुं न शक्नोति। किन्तु अंधकारः यदा प्रकाशः नश्यति तस्मिन्नेव क्षणे अंधकारः आविर्भवति। यदि विद्युत् गच्छति, प्रकाशः गच्छति रात्रौ, तदा तस्मिन्नेव क्षणे अंधकारः सर्वमावृणोति। यदि अंधकारः भावपदार्थः तर्हि तावज्झटिति कथम् अभिव्यक्तुं शक्नोति इति प्रश्नः आयाति। तस्य उत्तरमिदम्: झटिति महाविद्युदादिवत् आविर्भवति। यथा महाविद्युत् वृष्टिकाले यथा विद्युत् झटित्याविर्भवति, तदा झटिति सर्वत्र प्रकाशः व्याप्नोति कञ्चित् कालम्। तथैव अस्य अंधकारस्यापि अयं स्वभावः, अयं झटित्याविर्भवति। नाम यदा प्रकाशो गच्छति तदा तस्मिन्नेव क्षणे झटित्याविर्भवति। तिरोभवति च, नाम यदा प्रकाशः आगच्छति तदा झटित्येव तिरोभवति। इति सिद्धान्तः, इति सिद्धान्तिनः पक्षः। अस्माकं मते तमः अथवा अंधकारः अपि कश्चन भावपदार्थः इति स्वीक्रियते। यदि अंधकारः भावपदार्थो भवति तर्हि श्रुतौ तस्याः सृष्टिर्न श्रूयते। आकाशः सम्भूतः इत्यस्ति, तथैव अंधकारः सम्भूतः इति तु नास्ति खलु। श्रुतौ तस्य सृष्टिर्न श्रूयते। तत्र किं समाधानम् इति चेत्, संसारहेतुदेहोपादानत्व अभावाच्च न श्रुतिषु सृष्टिप्रक्रियायाम् आम्नातः इत्यविरोधः। यद्यपि अंधकारः भावपदार्थः, तथापि अस्य अंधकारस्य देहोपादानत्वं नास्ति। यथा पंचभूतानि देहस्य उपादानानि भवन्ति, देहस्य कारणानि भवन्ति, तथा अयम् अंधकारः देहस्य कारणं न भवति। तस्मात् तस्य सृष्टिप्रक्रियायां ग्रहणेन
किमपि प्रयोजनं नास्ति इति कृत्वा श्रुत्या अंधकारस्य सृष्टिः नोक्तः इत्यभिप्रायः। संसार हेतु देहोपादानत्व अभावात् अंधकारस्य संसार हेतु देहोपादानत्वं नास्ति। देहः संसार हेतुः, तस्य संसार हेतुभूतस्य देहस्य उपादानत्वम् अंधकारस्य नास्ति इत्यस्मात् श्रुतिषु सृष्टिप्रक्रियायाम् अंधकारः न आम्नातः, अंधकारस्य सृष्टिः न श्रुतः इति अविरोधः। सिद्धान्तस्य श्रुतेश्च एवं अविरोधः। इदानीं नैयायिकादिभिः दिक् कालः इति पदार्थाः स्वीकृताः सन्ति। नवद्रव्येषु दिक् कालः इति पदार्थद्वयं परिगणितं वर्तते नैयायिकैः। आकाशात् पृथक् एतौ पदार्थौ नवद्रव्येषु परिगणिताः सन्ति। एतयोः पदार्थयोः का गतिः इति चेत् उच्यते दिक्कालौ तु अप्रामाणिकत्वात् न उक्तौ। श्रुतिषु दिक्कालौ नोक्तौ। आत्मनः आकाशसम्भूतः इत्यस्ति, आत्मनः दिक् सम्भूतः सम्भूता, आत्मनः कालः सम्भूतः इति न श्रूयते खलु। तस्मात् दिक्कालौ नाम नैयायिकैः वैशेषिकैः पदार्थत्वेन अभिमतौ दिक्कालौ अप्रामाणिकौ, तयोर्विषये प्रमाणं नास्ति। दिक् इति कश्चन पृथक् पदार्थो वर्तते, पृथक् द्रव्यं वर्तते। कालः इति अन्यत् किञ्चित् द्रव्यं वर्तते इत्यत्र प्रमाणं नास्ति। दिक्कालौ तु अप्रामाणिकत्वात् नाम तयोः द्रव्यत्वे प्रमाणं नास्ति इति एतौ पदार्थौ सृष्टिप्रक्रियायां नोक्तौ। तर्हि वयं पूर्वादिक् पश्चिमादिक् इति व्यवहरामः खलु। अस्माकं व्यवहारः कथमुपपद्यते इति चेत् आकाशस्यैव दिग्व्यवहारजनकत्वसम्भवात् दिशः श्रोत्रम् इति श्रुतेश्च। आकाशस्य एव दिग्व्यवहारजनकत्वसम्भवात् पूर्वादिक् पश्चिमादिक् इति दिक् इति व्यवहारः क्रियते। सः आकाशस्य कस्यचित् भागे एव तादृशः व्यवहारः क्रियते। आकाशस्य एव एकस्यैव आकाशस्य कश्चित् भागः दिक् इत्युच्यते। इत्युक्ते आकाशः एव वस्तुतः दिक् इति व्यवह्रियते। तत्र दिक् नामकः कश्चन अन्यः कश्चिदन्यद्रव्यं नास्ति, कश्चन अन्यः पदार्थः नास्ति। आकाशात् पृथक्
कश्चन पदार्थः न अंगीकरणीयो भवति। अपि च श्रुतौ अपि दिक् एव आकाशः इत्यत्र किञ्चित् लिङ्गं वर्तते। दिशः श्रोत्रम् इति श्रुतेश्च श्रोत्रस्य उपादानकारणम् आकाशः इति सिद्धान्तः। एतत्तु नैयायिकाः अपि प्रायः अङ्गीकुर्वन्ति। वस्तुतः नैयायिकमते तु आकाशः एव श्रोत्रम् इत्युच्यते। आकाशः श्रोत्रेन्द्रियम् आकाशस्य कार्यम् इति तैर्नाङ्गीक्रियते। कुतः कर्णषष्कुल्यवच्छिन्नं नभः श्रोत्रम् इति नैयायिकानां मते श्रोत्रस्य लक्षणम्। श्रोत्रः इत्युक्ते कर्णषष्कुल्यवच्छिन्नं नभः, नाम आकाशः एव श्रोत्रेन्द्रियम् इति नैयायिकानां मतम्। किन्तु अस्मन्मते श्रोत्रेन्द्रियम् आकाशात् सम्भूतम्, आकाशात् श्रोत्रेन्द्रियं सम्भूतम् इत्यस्माकं मतम्। आकाशात् श्रोत्रेन्द्रियं सम्भूतम् इति तु निश्चितम्। श्रुतौ दिशः श्रोत्रम् इत्यस्ति। दिशः श्रोत्रम् इति श्रुतेश्च तस्मात् किम् अवगन्तुं शक्यते? आकाशः एव दिक् इति। श्रोत्रस्य कारणम् आकाशः। श्रुतौ दिशः श्रोत्रम् इत्यस्ति इत्युक्ते दिक् एव आकाशः, आकाशः एव दिक्शब्दवाच्यः इति निश्चेतुं शक्यते इत्यभिप्रायः। नाम आकाशस्य एव दिग्व्यवहारजनकत्वम् इत्यत्र दिशः श्रोत्रम् इति श्रुतिरपि प्रमाणम् इत्यभिप्रायः। कालस्तु अविद्या एव, कालस्तु अविद्या एव। कालः नाम कश्चन पृथक् पदार्थो नास्ति, अविद्या एव कालः इत्युच्यते इति ग्रन्थकृतः अभिप्रायः। तस्याः एव सर्वाधारत्वादिति। कुतः कालः एव नाम अविद्या एव कालः भवितुमर्हति इति चेत् तस्याः अविद्यायाः सर्वाधारत्वात्, सर्वस्यापि उपादानत्वेन सर्वस्य आधारभूता भवति अविद्या। यथा कालः सर्वाधारः, सर्वं काले वर्तते, सर्वं जगत् काले तिष्ठति, तथैव सर्वं जगत् अविद्यायां तिष्ठति। अविद्याकार्यत्वात्, तस्मात् अविद्या एव कालः इति ग्रन्थकृत् चिन्तयति। तस्य मतमिदं प्रायः सर्वैः वेदान्तिभिरिदं नाङ्गीकरणीयम्। क्वचित्तु अविद्याचैतन्यसम्बन्धः कालः इति स्वीकृतो वर्तते। अविद्याचैतन्यसम्बन्धः कालः इति क्वचिदन्यत्र स्वीकृतो वर्तते। अत्र आचार्यैः अविद्या एव कालः इति स्वीकृतः अस्ति। तानि च सूक्ष्माणि अपञ्चीकृतानि पञ्चमहाभूतानि अमूर्ताख्यानि
कारणैक्यात् सत्वरजस्तमो गुणात्मकानि सत्वांश प्राधान्येन ज्ञानक्रियाशक्त्यात्मकम् एव एकं स्वच्छद्रव्यं चित्ररूपम् इव मिलित्वा जनयन्ति। तानि च सूक्ष्माणि एतानि महाभूतानि पंचमहाभूतानि अव्याकृतादुत्पन्नानि सूक्ष्माणि भवन्ति। तानि भूतानि सूक्ष्माणि भवन्ति नाम इन्द्रियग्राह्याणि न भवन्ति। अत्र सूक्ष्मत्वं नाम अनुद्भूतगुणत्वम् इत्यर्थः। यत् अनुद्भूतगुणं भवति तत् सूक्ष्मम् इत्युच्यते। वस्तुतः सूक्ष्मे आकाशे शब्दगुणः अस्ति वा इति चेत् अस्ति। शब्दगुणः सूक्ष्मे अप्याकाशे वर्तते, किन्तु सः गुणः उद्भूतो न भवति, अनुद्भूतगुणः इत्युच्यते। किन्तु पंचीकरणादूर्ध्वम् एव आकाशादिषु शब्दादयो गुणाः उद्भूताः भवन्ति। उद्भूताः इत्युक्ते इन्द्रियग्रहणयोग्याः भवन्ति इत्यभिप्रायः। इन्द्रियेण ग्रहीतुं योग्याः भवन्ति। इदानीं ते इन्द्रियेण ग्रहीतुं योग्याः न सन्ति इत्यतः एतानि भूतानि सूक्ष्माणि इत्युच्यन्ते। सूक्ष्माणि अपंचीकृतानि, यतः अपंचीकृतानि तस्मात् सूक्ष्माणि। पंचमहाभूतानि एतानि पंचमहाभूतानि अमूर्ताख्यानि। सूक्ष्माणि भूतानि अमूर्ताख्यानि भवन्ति। कारणैक्यात् एतेषां स्वीयेन कारणेन ऐक्यं वर्तते। नाम कार्यं कारणादभिन्नम् इति न्यायः। तस्मात् एतानि भूतानि अविद्यायाः अभिन्नानि सन्ति। तस्मात् अविद्यायां वर्तमानाः त्रयोऽपि गुणाः एषु भूतेष्वपि सन्ति। सत्वरजस्तमो गुणात्मकानि। यथा अविद्या सत्वरजस्तमो गुणात्मिका भवति, तथैव एतान्यपि भूतानि सत्वरजस्तमो गुणात्मकानि भवन्ति। त्रयः अपि गुणाः एषु पञ्चस्वपि भूतेषु विद्यन्ते। तत्र सत्वांश प्राधान्येन इदानीम् अंतःकरणस्य सृष्टिः उच्यते। एतेषाम् अस्माभिः तत्त्वबोधे वा वेदान्तसारे वा किं पठितम्, एतेषां पंचमहाभूतानां सात्विकांशात् समष्टिसात्विकांशात् अंतःकरणं सम्भूतम् इति अन्यत्र पठितं वर्तते। सत्वांश प्राधान्येन नाम आकाशादीनां समष्टिसात्विकांशात् इत्यभिप्रायः। आकाशस्य सात्विकांशः, वायोः सात्विकांशः, एवं पंचानां भूतानां
ये सात्विकांशाः सन्ति तैः मिलितैः अंतःकरणं जन्यते, मिलित्वा जनयन्ति। ते पंच सात्विकांशाः मिलित्वा अंतःकरणं जनयन्ति। अस्य अंतःकरणस्य विशेषः कः इति चेत् ज्ञानक्रियाशक्त्यात्मकम्। इदम् अंतःकरणं ज्ञानक्रियाशक्त्यात्मकम्। न इदम् अंतःकरणं न सूक्ष्मशरीरमेव उच्यते। सूक्ष्मशरीरं मिलित्वा उच्यते। तत्र भेदो भवति। तत्र कश्चन भागः अंतःकरणं, किंचित् प्राणः इत्युच्यते। सत्त्वांश प्राधान्येन, अत्र सत्त्वांश प्राधान्येन इत्युक्ते तत्र रजोंशः अप्यस्ति, ईषद् रजोंशः अप्यस्ति, किन्तु प्राधान्येन सत्त्वांशः इत्यवगन्तव्यं भवति। कुतः इति चेत् तत्र प्राणः अप्यस्ति, क्रियाशक्तिप्रधानः प्राणः अप्यस्ति। तस्मात् सत्त्वांश प्राधान्येन इत्युक्ते सत्त्वांशः ईषद् रजोंशः अपि मिलित्वा ज्ञानक्रियाशक्त्यात्मकम्। ज्ञानशक्तिः क्रियाशक्तिः इति शक्तिद्वयं तस्मिन् सूक्ष्मशरीरे वर्तते। क्वचित्तु इच्छाशक्तिरपि स्वीक्रियते। अत्र इच्छाशक्तिरपि ज्ञानशक्तौ एव अंतर्भूता इति मत्वा शक्तिद्वयमेवोक्तं वर्तते। ज्ञानक्रियाशक्त्यात्मकम् एकं स्वच्छद्रव्यम्, एकं स्वच्छद्रव्यम्। स्वच्छद्रव्यम् इत्युक्ते तस्य द्रव्यस्य चित् प्रतिबिम्बग्रहणे सामर्थ्यं विद्यते इत्यतः स्वच्छद्रव्यम् इत्युच्यते। यथा दर्पणः, दर्पणस्य मुखप्रतिबिम्बग्रहणे सामर्थ्यं वर्तते इत्यतः स्वच्छद्रव्यम् इत्युच्यते। तथैव अस्य सूक्ष्मशरीरस्यापि चित्प्रतिबिम्बग्रहणे सामर्थ्यं वर्तते इति कृत्वा तत् स्वच्छद्रव्यम् इत्युक्तं भवति। चित्ररूपम् इव, अत्र दृष्टान्तः पंचमहाभूतानि मिलित्वा एकं द्रव्यं जनयन्ति इत्यत्र दृष्टान्तः चित्ररूपम् इव। यथा बहूनि रूपाणि, अत्र रूपाणि इत्युक्ते वर्णाः इत्यभिप्रायः। यथा रक्तवर्णः, पीतवर्णः, हरितवर्णः, श्वेतवर्णः, एवं बहवो वर्णाः मिलित्वा एकं नूत्नं वर्णं जनयन्ति। तदेव चित्ररूपम् इत्युच्यते। नाना रूपाणि मिलित्वा एकं नूत्नं रूपं जनयन्ति, तदेव चित्ररूपम् इत्युच्यते। चित्ररूपम् इत्युक्ते तत्र पृथक् अयं रक्तः इति वक्तुं न शक्यते, एकमेव रूपम्। नैयायिकैः चित्ररूपम् इति अन्यदेव रूपम् अङ्गीकृतं वर्तते। रक्तादिभिः रूपैः पृथक् सर्वैः रूपैः जन्यम् एकं चित्ररूपं नैयायिकैरङ्गीकृतं वर्तते। तस्मात् तदेव चित्ररूपम् अत्र दृष्टान्तरूपेण उपस्थापितं वर्तते।
चित्ररूपम् इव तथैव पञ्चभूतानि मिलित्वा पृथगेकं द्रव्यं जनयन्ति इत्यभिप्रायः। यथा प्रत्येकं रूपम् एकः गुणः इति नैयायिकैरङ्गीक्रियते। एकं रूपम् इत्युक्ते एकः गुणः। रक्तम् इति कश्चन गुणः, नीलम् इति कश्चन गुणः, पीतम् इति कश्चन गुणः। एते सर्वे गुणाः मिलित्वा अन्यत् एकं रूपम् उत्पादयन्ति। सः अन्यः गुणः, नूतनः गुणः। तथैव पञ्चभूतानि मिलित्वा एकं नूतनं द्रव्यम् उत्पादयन्ति। पञ्चभूतानि पृथक् द्रव्याणि, ते मिलित्वा एकं नूतनं द्रव्यं जनयन्ति इत्यभिप्रायः। तस्य च ज्ञानशक्तिप्रधानांशोऽन्तःकरणम्, एतत् अग्रिमे पाठे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।